पीला चंदन संकल्प, पीला चंदन। ओम विष्णु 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 पूर्वोच्चारित ग्रह गुण गण विशेषण विशिष्टायां स्वपनतौ अमह गोत्रोत्पन्नो मम नामधेयमानस्य प्रतिनिधिभूतोऽहम् अम्लीन गोत्रोत्पन्नस्य सोमी महानायक नामधेयस्य क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत कश्यप गोत्रोत्पन्नस्य विशाल नायर घृतकौशिक गोत्रोत्पन्नस्य चंद्रशेखर मिश्रा मित्तल गोत्रोत्पन्नस्य आशीष जैन मीन गोत्रोत्पन्नस्य अर्सवीर गोयल गोत्रोत्पन्नस्य आशुतोष कट्याल कश्यप गोत्रोत्पन्नस्य राहुल गुप्ता बलपुरा गोत्रोत्पन्नस्य मत्तेला श्रीनिवास कश्यप गोत्रोत्पन्नस्य कपिल भिंडोरा गल गोत्रोत्पन्नस्य चंद्रिका चौधरी सिंगला गोत्रोत्पन्नस्य पवन सिंह वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा व्यास गोत्रोत्पन्नस्य चंद्रशेखर अत्रि गोत्रोत्पन्नस्य अनुराग सांडल्य गोत्रोत्पन्नस्य रीता व्रताकर कश्यप गोत्रोत्पन्नस्य सजित कुमार विश्वामित्र गोत्रोत्पन्नस्य सौभिक मित्र गोची गोत्रोत्पन्नस्य चंद्रकरण मोहनदास नायक भरद्वाज गोत्रोत्पन्नस्य सूर्यमौलेश्वर मौर्य नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो गोयल गोत्रोत्पन्नस्य आयुष जैन वच्छावदिया गोत्रोत्पन्नस्य मेहुल कुमार हरितास गोत्रोत्पन्नस्य अस्वार्थ गोरंतरा कश्यप गोत्रोत्पन्नस्य शालिनी बी खरे पराशर गोत्रोत्पन्नस्य प्रणय पांडा शिवा गोत्रोत्पन्नस्य सांगरी अशोक एतेषां यजमानजनानां प्रथम परम कल्याणार्थं यजमानस्योपरि भगवान् श्री भैरवदेवता कृपा प्राप्त्यर्थं महोत्सवे श्री भैरवदेवता पूजनोपरांत होमोपरांत पीलादान संकल्पं च अहं करिष्ये। सत्यासन्तु यजमानस्य कामः। कुंकुंदान संकल्पं ओम विष्णु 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 पूर्वोच्चारित ग्रह गुण गण विशेषण विशिष्टायां स्वपनतौ अमो गोत्रोत्पन्नो मम नामधेय यजमानस्य प्रतिनिधिभूतोऽहम् उपमन्यु गोत्रोत्पन्नस्य सौम्यादि त्रिवेदी क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत मित्तल गोत्रोत्पन्नस्य आशीष जैन मीन गोत्रोत्पन्नस्य अर्षवीर कश्यप गोत्रोत्पन्नस्य राहुल गुप्ता एकनौरिया गोत्रोत्पन्नस्य गुंजन एकनौरिया बलपुला गोत्रोत्पन्नस्य मत्तेला श्रीनिवास गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी पूतमासा गोत्रोत्पन्नस्य विजय कुमार माधव राव देसाई सांडिल्य गोत्रोत्पन्नस्य श्री विद्या राघवन हजी रमेश सांडिल्य गोत्रोत्पन्नस्य स्कंद शेखर वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा सांडिल्य गोत्रोत्पन्नस्य रीता व्रताकर कश्यप गोत्रोत्पन्नस्य रचित कुमार गोची गोत्रोत्पन्नस्य चंद्रकरण मोहनदास नायक अदिति अलीमन अविरल कश्यप गोत्रोत्पन्नस्य अजिदेव भरद्वाज गोत्रोत्पन्नस्य सूर्यमौलेश्वर मौर्य गोयल गोत्रोत्पन्नस्य आयुष जैन हरिदास गोत्रोत्पन्नस्य अस्वार्थ गोरंतला कश्यप गोत्रोत्पन्नस्य शालिनी बीकरी एतेषां यजमानजनानां परम कल्याणार्थं यजमानस्योपरि श्री भैरवदेवता कृपा प्राप्त्यर्थं अद्य से पूजनोपरांत होमोपरांत कुमकुम दान संकल्पं च अहं करिष्ये। सत्यासन्तु यजमानस्य कामः। विष्णु पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां स्वपन्नतौ अमोघ गोत्रोत्पन्नो अमोघ नामधेयो यजमानस्य प्रतिनिधिभूतोऽहम् क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत मित्तल गोत्रोत्पन्नस्य आशीष जैन गोयल गोत्रोत्पन्नस्य आशुतोष कटियार इग्नोरिया गोत्रोत्पन्नस्य गुंजन इग्नोरिया बलपुरा गोत्रोत्पन्नस्य मतेला श्रीनिवास कश्यप गोत्रोत्पन्नस्य पुष्पानंद गुप्ता कश्यप गोत्रोत्पन्नस्य कपिल भिंडोरा गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी देवी सेठी गोत्रोत्पन्नस्य सतीश सिंगला गोत्रोत्पन्नस्य पवन सिंह वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा सांडिल्य गोत्रोत्पन्नस्य रीता व्रताकर गोची गोत्रोत्पन्नस्य चंद्र किरण मोहनदास नायक कश्यप गोत्रोत्पन्नस्य लक्ष्मी परसौर मणि संडी नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो उपमन्यु गोत्रोत्पन्नस्य गिरिधर प्रकाश गोयल गोत्रोत्पन्नस्य आयुष जैन वचावंदिया गोत्रोत्पन्नस्य मेहुल कुमार हरिदास गोत्रोत्पन्नस्य अस्वाल गोरंतला कश्यप गोत्रोत्पन्नस्य शालिनी बी खरे पराशर गोत्रोत्पन्नस्य प्रणय पांडा शिवा गोत्रोत्पन्नस्य सांगरी अशोक कुमार एतेषां यजमानजनानां परम कल्याणार्थं श्री भैरव देवता कृपा प्राप्त्यर्थम अद्य पीलादान संकल्पम पीला धागा संकल्पम च अहं करिष्ये। सत्यासन्तु यजमानस्य कामः। फूल टोकरी दान संकल्पम। फूल टोकरी दान संकल्पम ओम विष्णु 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 पूर्वोच्चार गुणगण विशेषण सोपनतौ वशिष्ठ गोत्रोत्पन्नोऽहं मोहन सर्वनाम देवयजमानस्य प्रतिनिधिभूतोऽहं क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत एकनोरिया गोत्रोत्पन्नस्य गुंजन एकनोरिया गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा गोची गोत्रोत्पन्नस्य चंद्रकरण मोहनदास नायक कश्यप गोत्रोत्पन्नस्य लक्ष्मी परसौरमणि संडी नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो गोयल गोत्रोत्पन्नस्य आयुष जैन हरिदास गोत्रोत्पन्नस्य अस्वार्थ गोरंतला कश्यप गोत्रोत्पन्नस्य शालिनी बेकरी तेषां यजमान जनानां परम कल्याणार्थं यजमानस्योपरि श्री भैरव देवता कृपा प्राप्त्यर्थं मो फूल टोकरी दान संकल्पं च अहं करिष्ये। सत्यासन्तु यजमानस्य कामः। कोने में डाल दो। नाम को तो शुरू करे होगा, नाम को जब हम भूले तब हम ध्यान देने पर अरे वो हम भी तो बहुत कह रहे हैं, नाम को तो जितने के उतने परे तो तुम्हारे पास है। अब विष्णु विष्णु भाई तुम रखो शुरू हो गए, नाम से स्टार्ट करना है, नाम से दुखने आपको नाम को तो जहाँ बोले बस वहीं स्टार्ट कर दो। फिर आप फिर तो हम देखें आपको कि आप कितने कर रहा है उसके नाम हम बोल रहे हैं वो फिर हम देखना। फिर आप तो बस जो देखोगे जहाँ हमने बोले कि जब प्रतिनिधि भूत हुआ फिर जो हमने नाम बोला तो बस आपको धर्म स्टार्ट करना। ओम विष्णु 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 पूर्वोच्चार संकल्पम दही के साथ हल्दी संकल्पम ओम विष्णु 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 पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां सोपनतौ अमो गोत्रोत्पन्नो अमोक नाम देव यजमानस्य प्रतिनिधिभूतोऽहं यजमानस्य प्रतिनिधिभूतोऽहं क्षत्रिय गोत्रोत्पन्नस्य धबल राजपूत घृतकौशिक गोत्रोत्पन्नस्य चंद्रशेखर मिश्रा मित्तल गोत्रोत्पन्नस्य आशीष जैन बलपुला गोत्रोत्पन्नस्य मद्देला श्रीनिवास शिवा गोत्रोत्पन्नस्य रम्या कश्यप गोत्रोत्पन्नस्य कपिला विंडोरा सिंगल गोत्रोत्पन्नस्य श्रेष्ठ अग्रवाल कश्यप गोत्रोत्पन्नस्य नीता पाठक कश्यप गोत्रोत्पन्नस्य सायनी टोनी कश्यप गोत्रोत्पन्नस्य पंकज कुमार गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी सांडिल्य गोत्रोत्पन्नस्य श्री विद्या राघवन हजी रमेश सांडिल्य गोत्रोत्पन्नस्य स्कंद शेखर कश्यप गोत्रोत्पन्नस्य सुनील विश्वास अंगीरस गोत्रोत्पन्नस्य संतोष जयंत अंगीरस गोत्रोत्पन्नस्य मणि अंगीरस गोत्रोत्पन्नस्य आदित्य सिंगला गोत्रोत्पन्नस्य पवन सिंह वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा सांडिल्य गोत्रोत्पन्नस्य रीता वृताकर गोची गोत्रोत्पन्नस्य चंद्रकरण मोहनदास नायक भरद्वाज गोत्रोत्पन्नस्य सूर्य मौलेश्वर मौर्य कश्यप गोत्रोत्पन्नस्य लक्ष्मी परसौरमणि सिंडी नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो गोयल गोत्रोत्पन्नस्य आयुष जैन बछावतिया गोत्रोत्पन्नस्य मेहुल कुमार हरिदास गोत्रोत्पन्नस्य अस्वार्थ गोरंतला कश्यप गोत्रोत्पन्नस्य शालिनी विखरे पराशर गोत्रोत्पन्नस्य प्रणय पांडा शिवा गोत्रोत्पन्नस्य सांगरी अशोक कुमार एतेषां यजमान जनानां परम कल्याणार्थं यजमानस्योपरि भक्ता श्री बटक भैरव देवता कृपा प्राप्त्यर्थं मो हल्दी के साथ दही स्थान संकल्पं च अहं करिष्ये। सत्या सन्तु यजमानस्य कामः। नारियल दान संकल्पम ओम विशेषण विशिष्टायां सोपुनतौ अमो गोत्रोत्पन्नो अमोक नाम देवमानस्य प्रतिनिधिभूतोऽहं क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत विष्णु मित्तल गोत्रोत्पन्नस्य आशीष जैन विष्णु गोत्रोत्पन्नस्य शुभांगनी अमृता बलपुरा गोत्रोत्पन्नस्य मद्देला श्रीनिवास कश्यप गोत्रोत्पन्नस्य पुष्पा नंदगुप्ता कपिल विंडोरा गोत्रोत्पन्नस्य गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी कश्यप गोत्रोत्पन्नस्य प्रीति देवी सांडल्य गोत्रोत्पन्नस्य श्री विद्या राघवन हाजी रमेश वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा सांडल्य गोत्रोत्पन्नस्य रीता प्रताकर विश्वामित्र गोत्रोत्पन्नस्य शौभिक मित्र गोची गोत्रोत्पन्नस्य चंद्रकरण मोहन दास नायक कश्यप गोत्रोत्पन्नस्य अभिषेक कुमार उमंग कुमार शिल्पी वर्मा कश्यप गोत्रोत्पन्नस्य लक्ष्मी परसौरमण संडी नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो हरितास गोत्रोत्पन्नस्य स्वात गोरंतला कश्यप गोत्रोत्पन्नस्य सालनी भी करे। एतेषां यजमान जनानां परम कल्याणार्थं यजमानस्य उपरि श्री देवता कृपा प्राप्त्यर्थं मो अद्य दिवसे नारियल दान संकल्पं च अहं करिष्ये। सत्यासन्तु यजमानस्य कामः। ॐ विद्युत्तमसमप्रभां मृगपस्थितां भीषण कन्या वीकरबालकीटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रगदासिकेटपिशिकां चापं गुणां तर्जनीं विभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां तारादिव्ये नमः। ध्यानार्थे आवाहनार्थे अक्षतपुष्पाणि समर्पयामि। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। नैवेद्यं निवेदयामि। नाभ्यासीदन्तरिक्षवंशीष्णो देवौ समृतताभ्याम्बु प्रतिसः श्रोत्रान्तरालोकान्तकृपयनु नैवेद्यं निवेदयामि। नैवेद्यान्ते आत्मन्यं जलं समर्पयामि। शेषोपचारार्थे पुष्पं पुष्पमालां प्रदापयामि। नैवेद्यं निवेदयामि। नाभ्या आसीदन्तरिक्षवंशीष्णो देवौ समवृतताभ्याम्बुमृतिसः श्रोत्रान् तथा लोकान् कल्पयन्नो नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। शेषोपचारार्थे नमस्करोमि। अनया पूजया प्रियन्तां न मम। शृङ्गारदान संकल्पम्। ॐ विष्णुर्विष्णुर्विष्णुः पूर्वोच्चारितग्रह गुणगण विशेषण षष्ठायां सोपनतौ अमोघ गोत्रोत्पन्नो अमोघ नामधेयं यजमानस्य प्रतिनिधिभूतोऽहं क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत मित्तल गोत्रोत्पन्नस्य आशीष जैन मीन गोत्रोत्पन्नस्य अरसवीर गोयल गोत्रोत्पन्नस्य आशुतोष कटियाल कश्यप गोत्रोत्पन्नस्य राहुल गुप्ता कपाला गोत्रोत्पन्नस्य एल राजेश्वरी गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा गोची गोत्रोत्पन्नस्य चंद्रकरण मोहनदास नायक कश्यप गोत्रोत्पन्नस्य लक्ष्मी परसौर मणिसंडी नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो गोयल गोत्रोत्पन्नस्य आयुष जैन हरिदास गोत्रोत्पन्नस्य अस्वार्थ गोरंतला कश्यप गोत्रोत्पन्नस्य सालनी बीखरे एतेषां यजमान जनानां परम कल्याणार्थं यजमानस्योपरि श्री भैरव देवता कृपा प्राप्त्यर्थं श्री तारादेव्या कृपा प्राप्त्यर्थं श्रृंगारदान संकल्पं च महं करिष्ये। सत्यासन्तु यजमानस्य कामः। संकल्पं ओम विष्णु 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 पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां सोपनतौ मम गोत्रोत्पन्नो मम नामधेयो यजमानस्य प्रतिनिधिभूतोऽहम्। उपमन्यु गोत्रोत्पन्नस्य सौम्या त्रिवेदी क्षत्रिय गोत्रोत्पन्नस्य विशाल नायर कश्यप गोत्रोत्पन्नस्य धवल राजपूत क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत कश्यप गोत्रोत्पन्नस्य विशाल नायर जमदग्नि गोत्रोत्पन्नस्य चैत्री धर मित्तल गोत्रोत्पन्नस्य आशीष जैन गोयल गोत्रोत्पन्नस्य आशुतोष कटियाल कश्यप गोत्रोत्पन्नस्य राहुल गुप्ता बलपुरा गोत्रोत्पन्नस्य मद्देला श्रीनिवास कश्यप गोत्रोत्पन्नस्य कपिल बिंडोरा कश्यप गोत्रोत्पन्नस्य रेणी कश्यप गोत्रोत्पन्नस्य अजतुल्लाईकर कश्यप गोत्रोत्पन्नस्य प्रीता पाठक गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी पूतमासा गोत्रोत्पन्नस्य विजय कुमार माधव राव देसाई सांडल गोत्रोत्पन्नस्य श्री विद्या राघवन हरि हजी रमेश वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा गोची गोत्रोत्पन्नस्य चंद्रकरण मोहनदास नायक अदिति अलीमन अभिरल कश्यप गोत्रोत्पन्नस्य अदिति देव कश्यप गोत्रोत्पन्नस्य अभिषेक कुमार उमंग कुमार शिल्पी वर्मा कश्यप सांडल गोत्रोत्पन्नस्य विपिन कुमार त्रिपाठी पंजाबी ब्राह्मण बनिया गोत्रोत्पन्नस्य निका प्रणव गोयल गोयल गोत्रोत्पन्नस्य आयुष जैन अशोक क्वेन। हरिदास गोत्रोत्पन्नस्य अस्वार्थ गोरंतला। कश्यप गोत्रोत्पन्नस्य सालनेमी खरे। पराशर गोत्रोत्पन्नस्य प्रणय पांडा। शिवा गोत्रोत्पन्नस्य सांगरी अशोक कुमार। भरद्वाज रतन गोत्रोत्पन्नस्य अमृत भरद्वाज। हरे कृष्णन आयुष एतेषां यजमानजनानां परम कल्याणार्थं यजमानस्योपरि श्री भैरव देवता कृपा प्राप्त्यर्थं तारा देव्यः कृपा प्राप्त्यर्थं चूड़िदान संकल्पं च महं करिष्ये। सत्यासन्तु यजमानस्य कामः। हल्दी गांठ संकल्पम ओम विष्णुर्विष्णुर्विष्णुः पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां सुपुनर्तौ अमोघ गोत्रोत्पन्नो अमोघ नामधेयो यजमानस्य प्रतिनिधिभूतोऽहं कश्यप गोत्रोत्पन्नस्य स्नेहा त्रिखा। उपमन्यु गोत्रोत्पन्नस्य सौम्या त्रिवेदी। क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत। कश्यप गोत्रोत्पन्नस्य विशाल नायर। घृतकौशिक गोत्रोत्पन्नस्य चंद्रशेखर मिश्रा। मित्तल गोत्रोत्पन्नस्य आशीष जैन। विष्णु गोत्रोत्पन्नस्य शुभांगनी अमृता। गोयल गोत्रोत्पन्नस्य आशुतोष कट्याल। कश्यप गोत्रोत्पन्नस्य राहुल गुप्ता। निश्चल गोत्रोत्पन्नस्य बलराज निश्चल। इकनौरिया गोत्रोत्पन्नस्य गुंजन इकनौरिया। बलपुला गोत्रोत्पन्नस्य मद्देला श्रीनिवास। कश्यप गोत्रोत्पन्नस्य पुष्पानंद गुप्ता। कश्यप गोत्रोत्पन्नस्य कपिल भिंडोरा। कश्यप गोत्रोत्पन्नस्य पंकज कुमार। गिल गोत्रोत्पन्नस्य संदिका चौधरी। अंगिरस गोत्रोत्पन्नस्य संतोष जयंत। अंगिरस गोत्रोत्पन्नस्य मिनी। अंगिरस गोत्रोत्पन्नस्य आदित्य सिंगला गोत्रोत्पन्नस्य पवन सिंह। वशिष्ठ गोत्रोत्पन्नस्य मुरली मनोहर शर्मा। बंसल गोत्रोत्पन्नस्य अभिषेक झुंझुनवाला अग्रवाल। सांडिल्य गोत्रोत्पन्नस्य रीता प्रताकर। गोची गोत्रोत्पन्नस्य चंद्रकरण मोहनदास नायक। कश्यप गोत्रोत्पन्नस्य अभिषेक कुमार उमंग कुमार शिल्पी वर्मा। कश्यप गोत्रोत्पन्नस्य लक्ष्मी परशुरमणि सिंडी। नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो। पंजाबी ब्राह्मण बनिया गोत्रोत्पन्नस्य रिका प्रणब गोयल। गोयल गोत्रोत्पन्नस्य आयुष जैन। वछावंदिया गोत्रोत्पन्नस्य मेहुल कुमार। रिताज गोत्रोत्पन्नस्य अस्वार्थ गोरंतला। कश्यप गोत्रोत्पन्नस्य सालिनी बी खरे। पराशर गोत्रोत्पन्नस्य प्रणय पांडा। शिवा गोत्रोत्पन्नस्य सांगरी अशोक कुमार। एतेषां यजमानजनानां परम कल्याणार्थं यजमानस्योपरि भगवत् श्री बटुकभैरव देवता कृपा प्राप्त्यर्थं श्री मातु तारा देव्या कृपा प्राप्त्यर्थं मध्यसे पीली हल्दी माला गाठ संकल्पं च अहं करिष्ये। संख्या सन्तु यजमानस्य कामः। वस्त्रदान संकल्पम ओम विष्णुर्विष्णुर्विष्णु पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां सोपनस्तवम गोत्रोत्पन्नो मम नामधेयं यजमानस्य प्रतिनिधिभूतोऽहं क्षत्रिय गोत्रोत्पन्नस्य धवल राजपूत। मित्तल गोत्रोत्पन्नस्य आशीष जैन। बलपुला गोत्रोत्पन्नस्य मध्येला श्रीनिवास। कश्यप गोत्रोत्पन्नस्य पुष्पानंद गुप्ता। कश्यप गोत्रोत्पन्नस्य कपिल भिंडोरा। गिल गोत्रोत्पन्नस्य चंद्रिका चौधरी। विश्वामित्र गोत्रोत्पन्नस्य सौभिक मित्र। गोची गोत्रोत्पन्नस्य चंद्रकिरण मोहनदास नायक। कश्यप गोत्रोत्पन्नस्य लक्ष्मी परशुरमणि संडी। नागेश्वर गोत्रोत्पन्नस्य प्रदीप कुमार कल्लो। पंजाबी ब्राह्मण बनिया गोत्रोत्पन्नस्य रेखा प्रणब गोयल। गोयल गोत्रोत्पन्नस्य आयुष जैन। हरिदास गोत्रोत्पन्नस्य अस्वार्थ गोरंतला। शिवा गोत्रोत्पन्नस्य सांगरी अशोक कुमार। एतेषां यजमानजनानां परम कल्याणार्थं यजमानस्य उपरि बटुक भैरव देवतः कृपा प्राप्त्यर्थं श्री तारादेव्यः कृपा प्राप्त्यर्थं मो पीतवस्त्रदान संकल्पं च अहं करिष्ये। सत्या सन्तु यजमानस्य कामः। हेलो हेलो फ्री हो। ॐ चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मोघा दग्निराजायत इदग्वं अविः प्रजननं मे अस्तु दतवीरग्वं सर्वगणग्वं सुस्ताये आत्मतनि प्रजातनि पशुतनि लोकसन्यवयसनि अग्निं प्रजां बहुलां मे करोत्पन्नं पयोरेतो असमासु दत्ता। ॐ इदग्वं अभिः प्रजननं मे अस्तु तदवीरग्वं द्रवगणग्वं सुस्ताये आत्मसनि प्रजा सनि पशुतनि लोकधन्यमयतनि अग्निं प्रजां बहुलां मे करोत्पन्नं पयोरेतो समासु दत्ता। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। जलेन शीतलीकरणं पतपै देवादिवन्दनमारोग्यार्थे ऐश्वर्याभिवन्दनं मन्त्रप्रथमाञ्जलिः। ॐ जगेन जगन्मय दन्तादेवात्मानि प्रथमान्यासन्नदे अनागं महिमाना तदन्यत्र पूर्वे साध्याः सन्ति देवा। हरि ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। हरि ओं गणाम्बिकाय च विद्महे कर्मसिद्धये च धीमहि तन्नो गौरी प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रा प्रचोदयात्। कुलकुमारे च विद्महे पीताम्बराय च धीमहि तन्नो बगला प्रचोदयात्। नानासुगन्धिपदपाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त्वा गृहाण परमेश्वरी चरणकमले सुमन्त्रपदपाञ्जलिं समर्पयामि। प्रदक्षिणा करेंगे चेति तानि प्रचरन्ति श्रीगास्तानि गङ्गिणः ते काग्वं सहस्रयोजने वदन्वानि तन्मति। आवाहनं न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यदपूजितं मया देव परिपूर्णं तदस्तु मे। बोलिए श्री तारा माई की जय, श्री दुर्गा मैया की जय, श्री पीताम्बरा माई की जय, श्री स्वामी जी महाराज की जय, श्री वनखंडेश्वर महादेव की जय, श्री धूमावती माई की जय, श्री स्वामी जी महाराज की जय, अपने अपने गुरु महाराज की जय, सब संतन की जय, धर्म की जय, वो धर्म का नाथ हो, प्राणियों में सद्भावना हो, विश्व का कल्याण हो, न पार्वती बताइए हर हर महादेव शंभू।